प्रभुं प्राणनादं विभुं विश्वनादं जगन्नाथनादं सदानन्दपाजमाजं भवद्भवभूतेश्वरं भूतनादं शिवं शङ्करं शर्भुनिशानमीडे गडेर्घट्यमानं तनौ सर्पजालजहाकालकालं गणेशादिपालं जटा जटा शिवं शङ्करं च रुशानशीरे मुदा माकरं मण्डनं मण्डयन्त्रं यहामण्डलं भष्णभुवशादरनादरं अनादिनकारं शिवं शङ्करं च रुशानशीरे शिवं शङ्करं च रुशानशीरे वटादोर्निवासं महाटाटहासं महापापनासं सदा सुप्रकाशगिरीशं गणेशं गिरेशं महेश्व शिवं शङ्करं च रोमेशानशीरे गिरीन्द्रामजा ददेहं देहं देहं गिरौस्थगिरहिता सदासन् गेहं गेहं परब्रह्मविभञ्ज मानञ्जमानञ्ज शिवं शङ्करश भूमेशानमीडे कपा कपालं त्रिशूलं कार्याप्तदानं दानं न सदाम्बोजप्राया कां दानं न बलिवर्धयानसुराणां प्रधानप्रतापं शङ्करीशभूमिशानमीडे रच्चन्द्रगात्रं गणानपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रं मित्रं शिवं सच्चरित्रं शिवं शङ्करं शकरो हारं सत्पहारं चिताबो विहारं विहारं भवं वे दशारं सदा निर्विकारं विकारं श्वशाने वसन्तं मनोजं दहन्तं हन्तं शिवं शिङ्करं शमीशानमीडे स्तवं यावस्थूलपा